श्रीमारुतिकवचम्। ॐ नमो भगवते विचित्रवीरहनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते। प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय। प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय शाकिनी डाकिनी ग्रह बन्धनाय काकिनी कामिनी ग्रह बन्धनाय ब्रह्मग्रह बन्धनाय ब्रह्मराक्षसग्रह बन्धनाय चोरग्रह बन्धनाय मारीग्रह बन्धनाय एहि एहि आगच्छ आगच्छ आवेशय आवेशय मम हृदये प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धन सर्वमुखबन्धन राजमुखबन्धन नारीमुखबन्धन सभामुखबन्धन शत्रुमुखबन्धन सर्वमुखबन्धन लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाप्रज्वलनाय प्रतापवज्रदेहाय अञ्जनागर्भसम्भूताय प्रकटविक्रमवीरदैत्यदानव यक्षरक्षो गणग्रह बन्धनाय भूतग्रह बन्धनाय प्रेतग्रह बन्धनाय पिशाचग्रह बन्धनाय। शाकिनी डाकिनीग्रह बन्धनाय, काकिनी कामिनीग्रह बन्धनाय, ब्रह्मग्रह बन्धनाय, ब्रह्मराक्षसग्रह बन्धनाय, चोरग्रह बन्धनाय, मारीग्रह बन्धनाय, एहि एहि, आगच्छ आगच्छ, आवेशय आवेशय, मम हृदये प्रवेशय प्रवेशय, स्फुर स्फुर, प्रस्फुर प्रस्फुर, सत्यं कथय, व्याघ्रमुखबन्धन, सर्वमुखबन्धन, राजमुखबन्धन, नारीमुखबन्धन, सभामुखबन्धन, शत्रुमुखबन्धन, सर्वमुखबन्धन, लङ्काप्रासादभञ्जन, अमुकं मे वशमानय, क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय, श्रीं ह्रीं क्लीं स्त्रिय आकर्षय आकर्षय, शत्रून् मर्दय मर्दय, मारय मारय, चूर्णय चूर्णय, खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु कुरु। ॐ ह्रां ह्रीं ह्रों ह्रैं ह्रां ह्र फट् स्वाहा। विचित्रवीर हनुमन् मम सर्वशत्रून् भस्मीकुरु कुरु। हन हन हुं फट् स्वाहा। 1100वारं जपित्वा सर्वशत्रून् वशमानयति, नान्यथा इति। श्रीमारुतिकवचं श्रीहनुमतार्पणमस्तु। ॐ श्रीमारुतये नमः।